ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्। ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं तदा यतनि नवनवामि नागाञ्च महात्मनं सायङ्काले पठेन्नित्यं प्रातःकाले विशेषिता तस्य विषभयं नास्ति सर्वत्र विजये भवेत्।